समुद्रस्य तटे स्थित्वा शान्तिमाप्नोति पूरुषः अस्य गाम्भीर्यतां दृष्ट्वा लभते हि महत्सुखम्। भोः मित्राणि, अधुना अहं समुद्रतीरे अटन्ती अस्मि। अत्र पश्यन्तु सरित्पतिः समुद्रः कथं दरीदृश्यते इति। अस्य समुद्रस्य नाम वर्तते अप्सरकोण्ड इति। अयम् उत्तरकन्नडमण्डले होन्नावरस्य समीपे वर्तते। अधुना सूर्यास्तः जातः, सायङ्कालः वर्तते। अयं समुद्रः बहु मनोहरः एवञ्च बहु विशालः अस्ति। अत्र तरङ्गाः आगच्छन्ति गच्छन्ति। एतत् सर्वं दृष्ट्वा अस्माकं मनः शान्तं भवति। अत्र प्रकृत्याः सौन्दर्यं रमणीयं वर्तते। भगवतः सृष्टिषु समुद्रः विशेषः वर्तते। मित्राणि, एषः अद्यतनस्य दिनस्य कश्चित् भागः आसीत्। पुनर्मिलामः। राम राम।